ीमहं देवी मारिराधयिषुशुभां स्तोषे प्रणमशिरसा ब्रह्मयोनिं सरस्वतीं सदा स देवि यत्किञ्चन् मोक्षवच्चादवत्पदं तत्सर्वं त्वय्य संयोगं योगवद्देवी संस्थितम् तमक्षरं परं देवि यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवि संस्थितं परमाणुवत् अक्षरं परमं ब्रह्मा विश्वं चेतक्षरात्मकं दारुण्यवस्थितो वह्नि च परमाणवः कदा त्वयि स्थितं ब्रह्मा जगच्चेदमशेषतः ओङ्काराक्षरसंस्थानं यत्तुदा विस्थिरास्थिरं तत्र मात्रात्रयं सर्वमस्ति यद्देविनास्ति च त्रयलोकास्त्रयो वेदा स्त्रैविद्यं पावकत्रयम् त्रीणी ज्योतिं त्रयो च त्रयो धर्मागमास्तदा त्रयो गुणास्त्रयः शब्दस्त्रयो वेदास्तदा श्रमाः त्रयःकालस्तदावस्थाः पितरोहर्निषादयः एतन्मातात्रयं देवी तव रूपं सरस्वती विभिन्नदर्शिनामाद्या ब्रह्मणो हि सनातनाः सोमसंस्थाभिः संस्था पाकसंस्था च सप्तयाः क्रियन्ते ब्रह्मवादिभिः अनिरुद्देश्यं तथा चान्यर्थमात्रान्वितं परम् अविकारक्षयदिवं परिणामविवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुं न चास्येन च तज्जिह्वा इन्द्रोऽपि वसवो ब्रह्मा चन्द्रार्कौ ज्योतिरेव च विश्वासं विश्वरूपं विश्वेशं परमेश्वरं साङ्ख्यावेदान्तवादोत्तमौ बहुशाखास्तिरीकृतौ अनादिमध्यनिधनं सदसन्न सदेव यत् एकत्वं नेकनाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रिगुणाश्रेयं नानाशक्तिमतामेकं शक्तिवैभविकं परम् सुखा सुखं महासौख्यरूपं त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलञ्च यत् अद्वैतावस्थितं ब्रह्म यचद्वैते व्यवस्थितं येर्दा नि चाये विनश्यन्ति चान्ये ये वा स्तूलाय च सूक्ष्मातिसूक्ष्माः ये वा भूमौ एतन्तरीक्षेण्यतो वा तेषां तेषां त्वत्त एवोपलब्धिः यच्चामूर्तं यच्च मूर्तं यद्वा भूतेष्वकमेक च किल चित् यद् दिव्यस्तिक्ष्मातलेखे न्यतो वा त्वत्सम्बन्धं च जगद्दात्री महं देवी मारि तोषे प्रणमशिरसा ब्रह्मयोनिं सरस्वतीं सदा स देवि यत्किञ्चन् तत्सर्वं त्वय्य संयोगं योगवद्देवि संस्थितम् तमक्षरं परं देवि यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवि संस्थितं परमाणुवत् अक्षरं परमं ब्रह्मा विश्वं चेतक्षरात्मकं दारुण्यवस्थितो वह्नि च परमाणवः तथा त्वयि स्थितं ब्रह्मा जगच्चेदमशेषतः ओङ्काराक्षरसंस्थानं यत्तुदा विस्थिरास्थिरं तत्र मात्रात्रयं सर्वमस्ति च त्रयलोकास्त्रयो वेदा स्त्रैविज्यम् पावकत्रयम् त्रीणी ज्योतिं शिवन्ना च त्रयो धर्मागमास्तधा त्रयो गुणास्त्रयः त्रयो वेदास्तधा श्रमाः त्रयःकालस्तदावस्थाः पितरोहर्निषादयः एतन्मातात्रयं देवी तवरूपं सरस्वती विभिन्नदर्शिनामाद्या ब्रह्मणो हि सनातनाः सोमसंस्थाभिः संस्था पाकसंस्था च सप्तयाः क्रियन्ते ब्रह्मवादिभिः अनिरुद्देश्यं तथा चान्यर्थमात्रान्वितं परम् अविकारक्षयदिवं परिणामविवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुं न चास्येन च तज्जिह्वा तां इन्द्रोऽपि वसवो ब्रह्मा चन्द्राकौ ज्योतिरेव च विश्वासं विश्वरूपं विश्वेशं परमेश्वरौ साङ्ख्यावेदान्तवादोत्तमौ बहुशाकास्तिरीकृतौ अनादिमध्यनिधनं सदसन्न सदेव यत् एकत्वम् एकनाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रिगुणाश्रेयं नानाशक्तिमतामेकं शक्तिवैभविकं परम् सुखा सुखं महासौख्यरूपं त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलञ्च यत् अद्वैतावस्थितं ब्रह्म यच्छद्वैते व्यवस्थितं ये विनश्यन्ति चान्ये ये, ये, सूच्छ्मा सूच्छ्मा ये वा स्थूलाय च सूक्ष्मातिसूक्ष्मा एवा भूमौ ये एतन्तरीक्षेण्यतो वा तेषां तेषां त्वत्त एवोपलब्धिः यच्चामूर्तं यच्च मूर्तं समस्तम् यद्वा भूतेष्वकमेक च किद्दिव्यस्तिक्ष्मातलेखे न्यतो वा त्वत्सम्बन्धं त्वत्स्वरैर्वञ्जनै जगद्दात्री महं देवी मारिराधयिषुशुभाम् तोषे प्रणमशिरसा ब्रह्मयोनिं सरस्वतीं सदा स देवी यत्किञ्चन् तत्सर्वं त्वय्य संयोगं योगवद्देवि संस्थितं तमक्षरं परं देवि यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवी संस्थितं परमाणुवत् अक्षरं परमं ब्रह्म विश्वं चैतक्षरात्मकं दारुण्यवस्थितो वग्निर्भौमाच्च परमाणवः तथा त्वयि स्थितं ब्रह्मा जगच्छेदमशेषतः ओङ्काराक्षरसंस्थानं यत्तुदा विस्थिरास्थिरं तत्र मात्रात्रयं सर्वमस्ति यद्देविनास्ति च त्रयलोकास्त्रयो वेदास्त्रैविद्यं पावकत्रयं त्रीणि ज्योतिं शिवन्ना च धर्मा त्रयो धर्मागमास्तधा, त्रयो गुणास्त्रयः शब्दस्त्रयो वेदास्तथा श्रमाः त्रयःकालस्तदावस्थाः पितरोहर्निषादयः एतन्मातात्रयं देवी तव रूपं सरस्वती विभिन्नदर्शिनामाज ब्रह्मणो हि सनातनाः सोमसंस्थाभिः संस्था पाकसंस्था च सप्तयाः शाश्वदुच्चारणादेवी क्रियन्ते ब्रह्मवादिभिः अनिरुद्देश्यं तथा चान्य अर्धमात्रान्वितं परम् अविकारक्षयदिवं परिणामविवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुं न चास्येन च तज्जिह्वा तां इन्द्रोऽपि ब्रह्मा चन्द्राकौ ज्योतिरेव च विश्वासं विश्वरूपं विश्वेशं परमेश्वरौ सांख्यावेदान्तवादोत्तमौ बहुशाखास्तिरीकृतौ अनादिमध्य निधनं सदसन्न एकत्वं नेखनाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रिगुणाश्रेयम् नानाशक्तिमतामेकम् शक्तिवैभविकं परम् सुखासुखं महासौख्यरूपम् त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलञ्च यत् अद्वैतावस्थितं ब्रह्म यच्छद्वैते व्यवस्थितं चाये विनश्यन्ति चान्ये एवा स्थूला स्तूलाय च सूक्ष्मातिसूक्ष्मा एवा ये वा भूमौ एतन्तरीक्षेण्यतो वा तेषां तेषां त्वत्त एवोपलब्धिः यच्चामूर्तं यच्च मूर्तं समस्तं।

तोषे प्रणमशिरसा ब्रह्मयोनिं सरस्वतीं सदा स मोक्ष यत्किञ्चन् तत्सर्वं त्वय्य संयोगं योगवद्देवी संस्थितं तमक्षरं परं देवि यत्र सर्वं प्रतिष्ठितम् अक्षरं परमं देवी संस्थितं परमाणुवत् अक्षरं परमं ब्रह्मा विश्वं चेदक्षरात्मकं दारुण्यवस्थितो वह्निर्भौमाच्च परमाणवः तथा त्वयि स्थितं ब्रह्मा जगच्छेदमशेषतः ओङ्काराक्षरसंस्थानं यत्तुदा विस्थिरास्थिरं तत्र मात्रात्रयं सर्वमस्ति यद्देविनास्ति च त्रयलोकास्त्रयो वेदास्त्रैविद्यं पावकत्रयं त्रीणि ज्योतिं शिवन्ना च त्रयो धर्मागमास्तधा त्रयो गुणास्त्रयः शब्दस्त्रयो वेदास्तथा श्रमाः त्रयःकालस्तदावस्थाः पितरोहर्निषादयः एतन्मातात्रयं देवी तव रूपं सरस्वती विभिन्नदर्शिनामाद्य ब्रह्मणो हि सनातनाः सोमसंस्थाभिः संस्था पाकसंस्था च सप्तयाः शास्वदुच्चारणादेवी क्रियन्ते ब्रह्मवादिभिः अनिरुद्देश्यं तथा चान्य र्धमात्रान्वितं परम् अविकारक्षयदिवं परिणामविवर्जितं तवैतत्परमं रूपं यन्न शक्यं मयोदितुं न चास्येन च तज्जिह्वा तां इन्द्रोऽपि ब्रह्मा चन्द्राकौ ज्योतिरेव च विश्वासं विश्वरूपं विश्वेशं परमेश्वरौ साङ्ख्यावेदान्तवादोत्तमौ बहुशाखास्तिरीकृतौ अनादिमध्यनिधनं निधनं सदसन्न एकत्वं नेकनाप्येकं भवभेदसमाश्रितम् अनाख्यं षड्गुणाख्यं च वर्गाख्यं त्रिगुणाश्रेयम् नानाशक्तिमतामेकम् शक्तिवैभविकं परम् सुखासुखं महासौख्यरूपम् त्वयि विभाव्यते एवं देवि त्वया व्याप्तं सकलं निष्कलञ्च यत् अद्वैतावस्थितं ब्रह्म यच्द्वैते व्यवस्थितं येर्दा चाये विनश्यन्ति चान्ये ये वा स्तूला ये च सूक्ष्मातिसूक्ष्माः ये वा भूमौ एतन्तरीक्षेण्यतो वा तेषां तेषां त्वत्त एवोपलब्धिः यच्चामूर्तं यच्च मूर्तं समस्त यद्वा भूतेष्वकमेकर्च कित् यद् वा त्वत्सम्बन्धं च इति श्रीमार्कण्डेयपुराणे त्रयोविंशोऽध्याये अश्वतरप्रोक्तमहासरस्वतीस्तवं सम्पूर्णम्